ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। ॐ। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। दधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। ॐ। हनुमासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। ॐ हनुमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। दधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। स्वापकाले पठे नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्।